रंगे सुषुवान् सन्वी वेश्येमदेवहितं यदायु ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न साक्षो हरिष्यनेमि स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति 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 ॐ नमस्ते गणपते त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कविदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं पुरुषं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवशोतारम् अवदातारम् अवदातारम् अवानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवादरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मया त्वमानन्दमयस्त्वं ब्रह्ममया त्वं सच्चिदानन्दनित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगतं ततो जायते सर्वं जगतं ततो तिष्ठति सर्वं जगतं त्वयि विश्यति सर्वं जगतं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा स्वं विष्णुः स्वं रुद्रः स्वं इन्द्रः स्वं अग्निः स्वं वायुः स्वं सूर्यः स्वं चन्द्रमाः स्वं ब्रह्मपूर्वस्वरो प्रणाली पुनरुच्चार्य प्रणाली तदनन्तरम् अनुस्वारः परतरः अर्धेन्द्रशीलं तारेण रुद्धम् एकत्वम् अनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपम् बिन्दुरुद्ररूपम् नादः सन्धानम् सरिता सन्धिः सैषा गणेशविद्या गणऋषि निश्चगायत्री छन्दः गणपतिर्देवता ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरस्रं पाशमङ्कुशधारिणं गदञ्चवर्णं हस्ते विभ्राणं मुषुकधरं रक्तं लम्बोदरं शुल्ककर्णकं रक्तवाससं रक्तगन्धानुयुक्ताङ्गं रक्तपुष्पे सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं अच्युतम् आविर्भूतं च शुष्टादो प्रकृते पुरुषात्परम् एवं ध्यायन्ति योगिनं सयोगी योगिना वरः नमो प्रातपदे नमो गणपते नमः प्रमदते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवस्काय श्रीवरदमूर्तये नमो नमः वेदतरश्रीशयोदिते स ब्रह्मभूयाय कल्पते स सर्वदा सुखं वेदते स सर्वविघ्नेन बाध्यते स पञ्चमहापापात्रं मुच्यते सायं ध्यानो सुखं पापं नाशयति प्रातर्ध्यानो रात्रिमुखं पापं नाशयति सायं प्रातः परिञ्जानो अपापो भवति सर्वदा ध्यानो पवित्रो भवति धर्मार्थकाम मोक्षं च विन्दति इदं कर्मशिष्यं शिशानेयं यो यदि मोहाद्यासति स पाप्यान् भवति सहस्रावर्तनाद्यं कामते तत्क्रमेण साधयेत् अनेन गणपतिरपि सिद्ध्यति स वाग्मी भवति चतुर्धा मनुष्यः जपति स विद्यावान् भवति पितरावृतवाक्यं ब्रह्माद्यावरणं विधातं विवेति कदाचिनेति यो दुर्वान् प्रवेदति स वैष्णवो भवति यो दारेति स यशोवान् भवति स मेधावान् भवति यो मोदक सहस्रेणति स वाञ्छित परमाप्नोति यः साध्यं समिलति स सर्वलभते अश्व ब्राह्मणान् सम्यगायित्वा सुखे वर्चस्वी भवति सूर्यग्रहे महानद्या प्रतिमा सन्निधो वा तत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविभवति य एवं वेद इत्युच्यते ॐ सहना भवतु सहनौ भुनक्तु सवीर्यं करवावहै तेजस्विनावधीतमस्तु
तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवांस्तनूभिः वैश्येम देवैतं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः साक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः।